श्री समर विजय कोटि साधकानंद धाटी परमशिव वधूटि पातुमां कामकोटि श्री कामकोटि शरणानां अस्माकं सा पराशक्ति परादेवता समर विजय कोटि रूपेण फलन्ति अस्मान् सर्वदा रक्षन्ति जागर्ति श्री विजयलक्ष्म्याः स्वागतपूर्णकुम्भं ददामः। परदेवता भक्त्यमृत सहितैः अनहंकारः ऐकमत्यपुरस्सर व्यवसायः त्यागबुद्धिः शत्रावपि द्वेषराहित्यं सर्वलोकमङ्गलानुशासनं अनृतपरिवर्जनं एकनायकत्वं परनारी सहोदरत्वं इत्येतैः साधितैः अष्टमङ्गलद्रवीः शीघ्रमेव विजयलक्ष्म्याः स्वागतपूर्णकुम्भं समर्पयिष्यामः। धनलक्ष्मी धान्यलक्ष्मी अभीष्टवरलक्ष्मी प्रसन्नताकरणव्यवसायेन विजयलक्ष्म्याः सामीप्यम् आसादयामः। सामवेद उपनिषदि या कामकोटि परादेवता सा हिमवतः पुत्री हेमाभरण शोभमाना ओंकार रूपिणी अकार उकार मकारात्मिका उमा ब्रह्मविद्या देवाना युद्ध विजय गर्वे प्रसक्ते अनहंकारं उपदिदेश। वयमपि प्रथमं अनहंकाराय ताम परां शक्तिं प्रार्थयामः। यस्य नाहंकृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् नायं हन्ति न हन्यते। आपदि किं करणीयं स्मरणीयं चरणयुगलमम्बायाः। इति हि प्रामाणिकोक्तिः। सैव पराशक्तिः अस्मद्भारतवर्षे महाराष्ट्रे तुलजाभवानी रूपेण काश्मीरेषु क्षीरभवानी रूपेण पांचालेषु ज्वालामुखी रूपेण गुर्जरेषु अंबाजी रूपेण उत्तरप्रदेशेषु विंध्यवासिनी रूपेण वंगेषु काली रूपेण कामरूपेषु कामाख्या रूपेण कर्नाटके चामुंडी रूपेण कांच्यां कामाक्षी रूपेण दक्षिणाग्रे कन्याकुमारी रूपेण एवं शतशः तत्र तत्र तदा तदा प्रजाः पुत्र निर्विशेषं रक्षन्ति जागर्ति। अद्य अवश्यकर्तव्यत्वेन जन्मभूमि रक्षार्थं हेमदाने प्रसक्ते एकतिलपरिमित हेमपुष्पं वा तत्तद्ग्रामे सन्निहितायाः हैमवत्याः पराशक्तेः चरणयोः अर्पयित्वा यदि जन्मभूम्यर्थं हेमप्रदानं क्रियते तदा सा विजयलक्ष्मीः क्षिप्रमेव जन्मभूमिम् आप्नुयात्। श्रीकामाक्ष्याः कटाक्षचिह्नेषु अमित्रेष्वपि मित्रभावः मुख्यं चिह्नम्। परनारीसहोदरत्वमपि कामाक्षी कटाक्षफलम्। शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनम् अमित्रं मित्रं लोष्टञ्च युवतिबिम्बोष्ठम्। अमार्गप्रवृत्तेषु शत्रुषु नियतं दण्डः पातनीयः परन्तु द्वेषराहित्येन अनहंकारेण च योद्धव्यम्। यथा धार्मिको राजा पराड्विवाको वा स्वमित्रं स्वपुत्रं वा अपराधिनं प्रेमास्पदमपि नियतं दण्डयति। द्वेषरहितः सन्नेव मैत्रीम् अपरित्यजन्नेव। तथैव शत्रुष्वपि युद्धसमयेऽपि मास्तु नः महामैत्रीपरित्यागः इति परा मास्तु नः महामैत्रीपरित्यागः इति परां देवतां प्रार्थयामः। पुनरपि भगवद्वाक्यं यस्य नाहंकृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान्
नायं हन्ति न हन्यते। अस्माकं धार्मिकिणी तु बुद्धिः प्रवर्तताम् इति प्रार्थयामः। तथा परेषामपि धार्मिकिणी तु बुद्धिः प्रवर्तताम्। अन्ततः प्रजासु नीतिसरणनिपुणैः राष्ट्रनिर्वाहमन्त्रिषु स्वस्वस्वच्छहृदि स्फुरिताः नीतिप्रकारविशेषाः समर्पणीया एव। अस्मिन् विकटसन्दर्भे अवश्यं समर्पणीया एव। परन्तु बाह्यसभारङ्गेषु प्रतिपक्ष उत्थापनदृष्ट्या न प्रचारणीयाः। युद्धे यावत् विजयो भवति तावत् राष्ट्रनिर्वाहकेषु मन्त्रिषु मैत्र्या मिथः नीतिप्रबोधः कार्यः। भारतीयानां सर्वेषां व्यवसायात्मिका बुद्धिः एकैव इह भवतात्। हृदये नः ईश्वरभक्तियोगः। अस्मद्रक्षाभटानां हस्ते दृढं शस्त्रमस्तु। श्रीरस्तु, विजयोस्तु, ध्रुवा नीतिरस्तु। यत्र योगेश्वरः कृष्णः, यत्र पार्थो धनुर्धरः, तत्र श्रीः विजयः, भूतिः, ध्रुवा नीतिर्मतिर्मम। धार्मिकवृन्दावने एकश्रुतिसामरस्यापन्न विविधनीतिस्वरविशेष वेणुनादकूजितकुञ्जं मातिक्रमे मा।